श्रीसूर्यकवचस्तोत्रं याज्ञवल्क्य उवाच। शृणुष्व मनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं सर्वसौभाग्यदायकं देदीप्यमाना मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुरीयते। शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः ज्ञानं धर्मगृणिः पातु वदनं वेदवाहनः जिह्नां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्दो प्रभाकरः पातु वच्च पातु जनप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा पूजपत्रके ददाति यः करे तस्य वशाकः सर्वसिद्धयः सुस्रातो यो जपेत् सम्यग्योदीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति इति श्रीमद् ज्वलमुनिविरचितं श्रीसूर्यकवचस्तोत्रम्।